वैभव प्रदाता श्री सूक्तम। हरि ओम। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमाद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मादेवी जुषतां कां शोष्मितां हिरण्यप्राकारां मार्दां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामियोपवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामोदारां त्वां पद्मे नेमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्य त्वां वृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्द्रायाश्च बाह्या अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि राष्ट्रे अस्मिन् कीर्तिमृद्धिं ददातु मे उक्षुपिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम समृद्धिं च सर्वां निर्नुद गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिषिणीम् ईश्वरीं सर्वभूतानां तामियोपवये श्रियं मनसः काममाकुतिं वाचा सत्यमसीमहि वसूनां रूपमनस्य मयि श्रीः श्रेयतां यशः कर्दमेन प्रजाभूता मयि संभव कर्दम श्रियं वासमे कुले मातरं पद्ममालिनीम् आपः श्रीजन्तुस्निग्धानि चिक्लितवसगृहे नीचदेवी मातरं श्रियं वासमे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां ह्य करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबुदं गावो दास्यो अस्मान् विन्देयं पुरुषानहम् यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशरथं च श्रीकामः सततं जपेत् पद्मानने पद्म उरु पद्माक्षि पद्मसंभवे त्वं मां भजस्व पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषतां देवी सर्वकामान् च देहि मे पुत्र पौत्र धनं धान्यम् अस्त्यस्वाधिकवे रतं प्रजानां भवश्री माता आयुष्मन्तं करोतु मां धनम् अग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो नाशुभा मतिः भवन्ति ते कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरी दिवो अभ्रश्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्मदिशो जहि पद्मप्रिय पद्मनि पद्महस्ते पद्मालये पद्मदलयाताक्षि विश्वप्रिय विष्णुमनो अनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मा सनसा विपुलकटितरी पद्मपत्रायताक्षि गम्भीरावर्तनाभिः स्तनभरनमिना शुभ्रवक्त्रोत्रिया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसितां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी च प्रसन्ना मम सर्वदा वराङ्कुशपाशमभितिमुद्रां करैर्वहन्तीं कमलासनस्थां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेमाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणी नमोऽस्तु ते सरसिजनिलये सरोजे हस्ते धवलतरांशुगन्धमाल्ये शोभे भगवती हरिवल्लभे मनोगे त्रिभुवनभूतिकरीं प्रसिद्धमह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णुप्रियसखीं देवीं नमाम्यच्युतवल्लभाम् महालक्ष्मी च विद्महे विष्णुपत्नीं च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवत्सस्य मायुष्यमारोग्यमाविदात् पवमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्यपापक्षुदपमृत्युभय भयशोकमनस्तापा नश्यन्तु मम सर्वदा य एवं वेद ॐ महादेवी च विद्महे विष्णुपत्नीं च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः।